रक्षामंत्री राजनाथ सिंह इस्राएल हमास संघर्षे आतंकवाद विरुद्धं विश्वे ऐक्यभावस्य आह्वानं कृतवान्। कथितं च अनेन निर्दोषजनाः न भवेयुः प्रभाविताः। हमास पक्षतः मिस्रकतरयोः मध्यस्थता प्रयासैः द्वे महिले स्वास्थ्यकारणात् मोचिते। फ्रांस देशस्य राष्ट्रपतिः इस्राएल यात्रायां शीर्षनेतृभिः सह मेलनं करिष्यति। बाइडेनः उक्तवान् यत् इस्राएल फिलिस्तीनयोः कृते समानरूपेण सुरक्षा शान्ति सम्मानम्। केंद्रीय गृहमंत्री अमित शाह अहमदाबादे नैकासां विकाससम्बद्ध कार्याणां करिष्यति उद्घाटनम्। कलोल इत्यत्र इफ्को समवायस्य नैनो डीएपी संयंत्रस्य करिष्यति लोकार्पणम्। वाणिज्योद्योग मंत्री पीयूष गोयलः सऊदी अरबस्य रियाद इत्यत्र 7तम भविष्य निवेश सम्मेलने भागग्रहणं करिष्यति। तत्र भारतीयैः सह अपि संवादं करिष्यति। आईसीसी विश्वचषक प्रतियोगितायाम् अद्य बांग्लादेश दक्षिणाफ्रीका दलयोः स्पर्धा। ह्यः अफगानिस्तान दलेन पाकिस्तान दलम् 8 स्तोभैः पराजितम्। देशे अद्य आमान्यते असत्ये सत्यतायाः प्रतीकभूतं दशहरा पर्व। रक्षामंत्री राजनाथ सिंह अरुणाचल प्रदेशे सैनिकैः सह शस्त्रपूजनं करिष्यति। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। रक्षामंत्री राजनाथ सिंह इस्राएल हमास इत्यनयोः मिथः प्रवर्तमाने संघर्षे उक्तवान् यत् आतंकवादं विरुध्य समग्र विश्वे ऐक्यभावं स्यात्। परमधुना एतद्विषये अपि चिन्तनीयं यत् निर्दोषजनाः एतेन प्रभाविताः न भवेयुः। असम राज्यस्य तेजपुर स्थाने एकं कार्यक्रमं सम्बोधयन् राजनाथ सिंह भारतीयसेनां भृशं प्रशंसितवान्। रक्षामंत्री उक्तवान् यदा कदापि देशः संकटग्रस्तः जातः तदा लोकानां सुरक्षा भारतीयसेनायाः वीरैः कृता। स उक्तवान् वयम् अनेन आश्वस्ताः स्मः यदि देशे किञ्चन सङ्कटम् आयास्यति तर्हि अस्माकं सेना सङ्कटं सम्मुखीकर्तुं सर्वथा सज्जमस्ति। हमास पक्षतः मिस्रकतरयोः मध्यस्थता प्रयासैः द्वे महिले स्वास्थ्यकारणात् मोचिते। उभे महिले वृद्धे स्तः। हमास समूहेन इतः प्राक् इस्राएल क्षेत्रे आक्रमणात् परं शुक्रवासरे संयुक्तराज्यामेरिकीय महिले द्वे विमुक्तीकृते। अक्टोबर मासस्य 7मे दिनाङ्के हमास समूहेन इस्राएल क्षेत्रे आक्रमणं कृतमासीत् यस्मिन् 400 जनानां मृत्युः अभवत्। तत्रैव 200 जनाः बद्धीकृताः। प्रधानमंत्री नरेंद्र मोदी जॉर्डन किंग अब्दुल्ला इत्यनेन सह दूरभाषया संवादं कृतवान्। प्रधानमंत्री मोदी एक्स इति जनसञ्चारपटले लिखितवान् यत् जॉर्डन इत्यस्य महामहिम किंग इत्यनेन अब्दुल्ला द्वितीयेन सह संवादं कृतवान्। पश्चिमैशिया स्थितौ चर्चा अभवत्। आवाभ्यां हिंसाभ्याम् आतंकवादे सामान्य नागरिकाणां मृत्युविषये च चिन्ता प्रकटिता। सुरक्षायाः अमानवीय स्थितेः च शीघ्र समाधानाय संयुक्तप्रयासानाम् आवश्यकता अस्ति इति। प्रधानमंत्री नरेंद्र मोदी IAEA इत्यस्य महानिदेशकेन राफेल मरियानो ग्रोसी इत्यनेन सह नवदिल्ल्यां सम्भाषितवान्। एक्स इति जनसञ्चारमाध्यमेन प्रधानमंत्री उक्तवान् यत् कार्बन उत्सर्जन मुक्तस्य भारतस्य प्रतिबद्धतां पूर्णां कर्तुं परमाणुऊर्जायाः भूमिकां वर्धयितुं नूतनानाम् आयमानानाम् अन्वेषणपरा चर्चा अभवत्। सहैव अल्पविकसितेषु अथ विकासशील देशेषु भोजनस्य, स्वास्थ्यस्य, जलशोधनस्य अथ प्लास्टिक इति अपघट्य पदार्थ प्रदूषणस्य च समस्यानां निरसनाय परमाणु प्रौद्योगिकी प्रयोगे अपि सविस्तरं चर्चा अभवत्। केंद्रीय गृहमंत्री अमित शाह गुजरात यात्रायाम् अस्ति। अमित शाह अद्य नैकासां विकास परियोजनानां शिलान्यासं करिष्यति।
यस्मिन् गान्धीनगरं निकषा मेहसाणा इत्यत्र खेलपरिसरस्य शिलान्यासं करिष्यति। नगरीय खेलपरियोजना अन्तर्गतम् अस्य खेलपरिसरस्य शिलान्यासं क्रियते। गृहमन्त्री अमित शाह मेहसाणा इत्यत्र बहुचरमाता मन्दिरं दर्शनार्थं गमिष्यति। सममेव अहमदाबादे नैनो DAP इति संयन्त्रं लोकार्पयिष्यति। साणन्द विधानसभायां विभिन्न विकासकार्याणां शिलान्यासं लोकार्पणमपि तत्र करिष्यति। वाणिज्योद्योग मंत्री पीयूष गोयलः सऊदी अरबस्य रियाद इत्यत्र भविष्य निवेश सम्मेलने भागग्रहणं करिष्यति। द्विदिवसीये अस्मिन् कार्यक्रमे पीयूष गोयलः सऊदी अरबस्य ऊर्जा मन्त्रिणा शहजादे अब्दुल अजीज बिन सलमान अल साउद इत्यनेन सह मेलनं करिष्यति। पीयूष गोयलः सऊदी अरबस्य विदेशमन्त्रिणा सह नूतनौद्योगिकनीतियुगे अर्थव्यवस्थाभ्यः रणनीतिविषये एकस्य सत्रस्य सहाध्यक्षतां करिष्यति। सः तत्र भारतीयसमुदायैः सह अपि संवादं करिष्यति। निर्वाचनायोगपक्षतः राष्ट्रीय जनसञ्चार पुरस्काराय जनसञ्चार संघटनेभ्यः प्रविष्टिः याचिताः। प्रविष्टयः डिसेम्बर मासस्य 10 दिनाङ्कं यावत् प्रदातुं शक्नोति। अस्य उद्देश्यं जनेभ्यः निर्वाचनप्रक्रिया मतदानसम्बद्धाः सूचनाः प्रदातुं जनसञ्चार संघटनानाम् उत्कृष्टयोगदानाय सम्मानप्रदानमस्ति। अग्रिमवर्षे जनवरी मासस्य 25 दिनाङ्के राष्ट्रीय मतदातृ दिवसावसरे 4 पुरस्काराः प्रदास्यन्ते। प्रतिवर्षम् अक्टोबर मासस्य 24 दिने विश्व पोलियो दिवसः आचर्यते। एषः दिवसः पोलियो इति औषधस्य अन्वेषणकर्त्रे वैज्ञानिकाय जोनास साल्क इत्येतस्मै समर्पितः भवति। जोनास साल्क इत्यस्य दलेन 55,90 वर्षे पोलियो इति औषधस्य गवेषणं कृतमासीत्। एतस्य दिनस्य मुख्योद्देश्यं पोलियो निमित्तं जनजागरणमस्ति। अथ जनाः स्वीयान् बालान् पोलियो इति औषधेः सेवनम् अवश्यं कारयेयुः इत्थं प्रोत्साहनम् अत्र क्रियते। यद्यपि विगतदशकात् भारतं पोलियो मुक्तमस्ति, तथापि प्रशासनं प्रतिवर्षं सूच्यौषधाभियानेन पोलियो रोगविरुद्धम् अभियानं प्रचालयति। एकदिवसीय विश्वचषक प्रतियोगितायाम् अद्य दक्षिण अफ्रीका दलं बांग्लादेश दलं च स्पर्धायै सम्मुखं भविष्यतः। एषा स्पर्धा मुम्बै महानगरस्य वानखेडे क्रीडाङ्गणे खेलिष्यते। वर्तमान विश्वचषक प्रतियोगितायाम् उभयोः दलयोः क्रीडा यात्राया परस्परं विरुद्धा अस्ति। ICC विश्वचषक प्रतियोगितायाम् अफगानिस्तान दलेन पाकिस्तान दलम् 8 स्तोभैः ह्यः पराजितम्। एकदिवसीयायां क्रिकेट क्रीडायां तावत् अफगानिस्तान दलस्य पाकिस्तान दलं विरुद्ध्य एषः प्रथमः जयः अस्ति। पाकिस्तानेन पणकं विजित्य प्रथमं क्रीडयता अफगानिस्तान दलस्य समक्षं 83,200 धावनाङ्काः लक्ष्यं स्थापितमासीत्। उत्तरे अफगानिस्तान दलेन स्तोभद्वयस्य हानौ एव लक्ष्यम् अधिगतमासीत्। अफगानिस्तान दलस्य क्रीडकः इब्राहिम जदरान इत्येषः 87 धावनाङ्कान् अर्जितवान्। तत्रैव रहमानुल्लाह गुरबाज इत्येषः 65 धावनाङ्कान् अर्जितवान्। अद्य देशे विजयादशमी पर्व हर्षोल्लासेन आमान्यते। एतत् पर्व रावणं विरुध्य भगवतः श्रीरामस्य विजयोत्सवं सूचयति। असत्ये सत्यस्य विजयं च सूचयति। अद्य एव शारदीय नवरात्राणां दुर्गापूजा अपि सम्पन्ना भवति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः च दशहरा पर्वणः शुभकामनाः देशवासिभ्यः अर्पितवान्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।